नमो नमः प्रतिदिनं संस्कृतं पार्ट 25 He is her brother एषः तस्याः अग्रजः He is their brother एषः तासाम् अग्रजः She is her friend एषा तस्याः सखी She is their friend एषा तासाम् सखी This is her house एतत् तस्याः गृहम् This is their house एतत् तासाम् गृहम् Thank you. धन्यवादः. Let us meet again. पुनर्मिलामः.